श्रीपादुकासहस्रं रत्नसामान्यपद्धतिः। श्रीमान् वेङ्कटनाथार्यः कवितार्किककेसरी वेदान्ताचार्यवर्यो मे सन्निधत्तां सदा हृदि। उदर्चिषस्ते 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 रङ्गेन्द्रपादावनि बहिर्मणीन् रङ्गेन्द्रपादावनि बहिर्मणीन् रङ्गेन्द्रपादावनि बहिर्मणीन् अन्तर्मणिरवं श्रुत्वा अन्तर्मणिरवं श्रुत्वा अन्तर्मणिरवं श्रुत्वा मन्ये रोमाञ्चिताकृतीन् मन्ये रोमाञ्चिताकृतीन् मन्ये रोमाञ्चिताकृतीन् विधेहि शौरेः विधेहि शौरेः विधेहि शौरेः मणिपादुके त्वं मणिपादुके त्वं मणिपादुके त्वं विपद्यमाने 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 मयि रश्मिजालैः मयि रश्मिजालैः मयि रश्मिजालैः आसीदताम् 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 अन्तककिङ्कराणाम् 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 वित्रासनान् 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 वेत्रलताविशेषान् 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 मुकुन्दपादावनी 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 मध्यनाड्या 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 मूर्धन्यया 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 निष्पततो मुमुक्षोः निष्पततो मुमुक्षोः निष्पततो मुमुक्षोः आब्रह्मलोकात् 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 अवलम्बनार्थम् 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 रत्नानि ते रत्नानि ते रत्नानि ते रश्मिगणं सृजन्ति रश्मिगणं सृजन्ति रश्मिगणं सृजन्ति आसूर्यभेद्याम् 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 रजनीं प्रजानां रजनीं प्रजानां रजनीं प्रजानाम् आलोकमात्रेण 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 निवारयन्ति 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 आमोघवृत्तिः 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 मणिपादरक्षे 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 मुरद्विषः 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 मूर्तिमती दया त्वं मूर्तिमती दया त्वं मूर्तिमती दया त्वं रङ्गेशपादावनी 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 तावकानां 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 रत्नोपलानां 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 द्युतयः स्फुरन्ति द्युतयः स्फुरन्ति द्युतयः स्फुरन्ति श्रेयः फलानां श्रेयः फलानां। श्रेयः फलानां। श्रुतिवल्लरीणां। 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 उपघ्नशाखा इव। उपघ्नशाखा इव। उपघ्नशाखा इव। निर्व्यपायाः। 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 कस्यापि पुंसः। कस्यापि पुंसः। कस्यापि पुंसः। कनकापगायाः। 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 पुण्ये सलीलम्। पुण्ये सलीलम्। पुण्ये सलीलम्। पुलिने शयाळोः। पुलिने शयाळोः। पुलिने शयाळोः। समीपवृत्तिः। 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 मणिपादुके त्वं। मणिपादुके त्वं। मणिपादुके त्वं। संवाहयन्तीव। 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 पदं करैः स्वैः। पदं करैः स्वैः। परं करैः स्वैः। दिदृक्षमाणस्य। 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 परं निधानं। परं निधानं। परं निधानं। स्नेहान्विते। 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 योगदशाविशेषे। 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 संवित्प्रदीपम्। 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 मणिपादरक्षे। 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 सन्धुक्षयन्तीव। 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 मरीचयस्ते। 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 समाधिभाजां। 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 तनुते त्वदीया। तनुते त्वदीया। तनुते त्वदीया। रङ्गेशपादावनी। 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 रत्नपङ्क्तिः। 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 स्थानं प्रयातुं। स्थानं प्रयातुं। स्थानं प्रयातुं। तमसः परं तत्। तमसः परं तत्। तमसः परं तत्। प्रदीपकृत्यं। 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 प्रभया महत्या। प्रभया महत्या। प्रभया महत्या। बध्नासि। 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 रङ्गेश्वरपादरक्षे। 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 मन्ये यथार्हं। मन्ये यथार्हं। मन्ये यथार्हं। मणिरश्मिजालैः। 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 सेवानतानां। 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 त्रिदशेश्वराणां। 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 शेषापटीं। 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 शेखरसन्निकृष्टां। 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 भजन्ति रङ्गेश्वर। भजन्ति रङ्गेश्वर भजन्ति रङ्गेश्वर। पादरक्षे पादरक्षे पादरक्षे। प्रकल्पयन्तः प्रकल्पयन्तः प्रकल्पयन्तः। विविधान् पुमर्थान् विविधान् पुमर्थान् विविधान् पुमर्थान्। उदर्चिषश्चिन्तयताम् उदर्चिषश्चिन्तयताम् उदर्चिषश्चिन्तयताम्। जनानां जनानां जनानां। चिन्तामणित्वं चिन्तामणित्वं चिन्तामणित्वं। मणयस्त्वदीयाः मणयस्त्वदीयाः मणयस्त्वदीयाः। कवितार्किकसिंहाय कल्याणगुणशालिने श्रीमते वेङ्कटेशाय वेदान्तगुरवे नमः।